अथ पंचमोऽध्यायः। ओम अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। अदध्यानम्। ओम घंटाशूलहलानि शङ्खमुसले चक्रन्दनुसायकम् हस्ताब्जैर्दधतीं गणान्दविलसत् शीतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगदामाधारभूतामः पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ओम क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च कृता मदबलाश्रयात् तावेव सूर्यतां तद्वत् अधिकारं तथैन्दवं कौबेरमदयाम्यञ्च चक्रादे वरुणस्य च तावेव पवनर्धिं च चक्रदुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिताः कृताधिकारास्त्रिदशाः ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रदुष्टुः। देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणदा स्मृतां रौद्रायै नमो नित्यायै गौर्यै धात्रे नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणदां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मी सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्याते तथैव कृष्णायै धूम्रायै सततं नमः आदिसौम्यादिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेदनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्रे भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेवे नमो नमः। चिदिरूपेण या कृष्णम् एतद्व्याप्य स्थिता जगद नमस्तस्यै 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 नमो नमः। स्तुतासुरे पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धतदैत्यदापिदेः अस्माभिरीशा च सुरेर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याय्यौ तोये जाह्नव्या नृपनन्दन। सा ब्रवीतान् सुरान् सुब्रूः भवद्भिः स्तूयते त्रगा शरीरकोशदश्च शास्याः समुद्भूता ब्रवीच्छिवा। स्तोत्रं ममैतन्मा क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशा यत्तस्याः पार्वत्या निसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया। ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः। ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम्। नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमं न्यायतां काप्यसो देवी गृह्यतां चासुरेश्वर। स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्विषां साधु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्तिते गृहे। ऐरावतसमानीतो गजरत्नं पुरन्दराद पारिजातस्तरुश्चायं तथैवोच्चैश्रवाहयः। विमानं हंससंयुक्तम् एतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीदं यदासीद्वेदसोद्भुतम्। निधिरेष महापद्मः समानीतोदनेश्वराद किञ्जल्किनीं ददौ चाब्धिः मालामम्लानपङ्कजाम्। छत्रं देवारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः। मृत्योरुत्क्रान्तिदा नाम शक्तिरीश त्वया हृदा पाशसलिलराजस्य भ्रातुस्तव परिग्रहे। निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यम् अग्निशौचे च वासते। एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वजशुम्भः सतता चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम्। इति चेति च वक्तव्या सा गत्वा वचनान् मम यदा चाभ्येति सम्प्रीत्या तदा कार्यं त्वया लघु। स तत्र गत्वा यत्रास्ते शैलोदेशेति शोभने सा देवी तां ततः प्राह श्लक्ष्णं मधुरया गिरा।
दूतः उवाच देवी दैत्येश्वर शुम्भः त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहदाज्ञः सर्वासु यः सदा देवयोनिषु निर्जिता किल दैत्यारिः स यदाह शृणुष्व तद् मम त्रैलोक्यमहिरं मम देवावशानुगाः यज्ञभागानहं सर्वान् उपाश्नामि पृथक् पृथक् त्रैलोके वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च कृत्वा देवेन्द्रवाहनं क्षीरोदमतुनोद्भूतम् अश्वरत्नममामरैः उच्चैः श्रवससंज्ञं तत् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यदो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमं भज त्वं चञ्चलापाङ्गी रत्नभूतासि वैयतः परमैश्वर्यमधुरं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा येदं धार्यते जगत् देवीवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि सादृशः किन्त्वत्र तत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूतः उवाच अवलिप्तासि मयिवं त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमान् तिष्ठेत् अग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवाः तस्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूत गौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चादिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये देव्याः दूतसंवादो नाम 5मोऽध्यायः।